ॐ विघ्नेश्वराय विराट पुरुष विश्वकर्मा विश्वब्रह्म परब्रह्मणे नमः। ॐ श्री मनोमया त्वष्टा शिल्पे विश्वज्ञ ब्रह्म सनार विश्वेश्वरं वीरब्रह्मेन्द्र स्वामी गुरुदेवताभ्यो नमः। ॐ सानग सनातन अगोनस प्रत्नस सुपर्णस ऋषिभ्यो नमः। पंचविश्यति पंचविश्योत्तर ऋषिभ्यो नमः। ॐ गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्मं तस्मै श्री गुरुवे नमः। श्री शिवं सूर्यनारायणाय विद्महे मद्विराट् पुरुषाय धीमहि तन्नो स्वयंभू गोविन्दमाम्ब समेत वीरब्रह्मेन्द्र स्वामी गुरुदेवताभ्यो नमः। श्री सिंहाद्रि सनारि विश्वेश्वराय विद्महे विराट पुरुषाय धीमहि तन्नो अवधूत अन्नपूर्ण समेत नाद ब्रह्मं प्रचोदयात्। ॐ गं गणाधिपतये नमः, दुं दुर्गायै नमः, सं सरस्वत्यै नमः, क्षं क्षेत्रपालकायै नमः। ॐ लं पृथ्वीतत्त्वात्मने विश्वकर्मणे नमः, गन्धं परिकल्पयामि। ॐ हं आकाशतत्त्वात्मने विश्वकर्मणे नमः, पुष्पं समर्पयामि। ॐ यं वायुवात्मने विश्वकर्मणे नमः, धूपमाग्रयामि। ॐ रं व्यानात्मने विश्वकर्मणे नमः, परं ज्योतिदीपं दर्शयामि। ॐ वं अमृततत्त्वात्मने विश्वकर्मणे नमः, अमृतोपचार आत्मनिवेदनं समर्पयामि। ॐ सं सर्वतत्त्वात्मने विश्वकर्मणे नमः, सर्वोपचार ताम्बूलं समर्पयामि। अहं समर्पयामि। भक्तवत्सला पाय मां रक्ष माम् अनुग्रहं दर्शनं देहि दर्शनं देहि दर्शनं देहि। ॐ ॐ ॐ लोकमाता मम सान्निध्यवासिने कुरु कुरु हं पट् स्वाहा। ॐ गुरुभ्यो नमः। ॐ श्री वीरब्रह्मेन्द्र स्वामी महामंत्रोपासक गुरु। ॐ विश्वेश्वर ब्रह्ममुद्दिश्य विश्वेश्वर ब्रह्म प्रीत्यार्थं विश्वेश्वर ब्रह्ममुपासिष्ये मंत्राजपं करस्ये अस्य श्री वीरब्रह्मस्तोत्र महामन्त्रस्य सिद्धयोगीश्वरः ऋषिं पङ्गिच्छन्दः परं ज्योति स्वरूपिणी परमात्मदेवता। ॐ हं बीजं, ॐ ह्रीं शक्तिः, ॐ क्रों कीलकं मम धर्मर्थ ऐश्वर्य काम्य मोक्ष पंचविधा पुरुषार्थ फलसिद्ध्यार्थे जपे विनियोगः करन्यासं कुर्यात्। ॐ अंगुष्ठाभ्या नमः, अन्तर्जानिभ्या नमः, सौं अनामिकाभ्या नमः, ह्रीं कनिष्ठाकाभ्या नमः, श्रीं करतलकरवृष्टाभ्या नमः, एवं हृदयादिज्ञानः। ॐ हृदयाय नमः, अयं शिरस्ये स्वहा, क्लीं शिखायै वौषट्, सौ कवचाय ह्रूं ह्रीं नेत्रत्रयाय वौषट्, श्रीं अस्त्राय फट् भूर्भुवस्वरोमिति दिग्बन्धमौनीन्द्र सुरवृन्दा वन्दिता पदं मन्दाकिनी दारिणम् आनन्दं मृगदारिणं विशतरं सद्भिः सदा सेवितं लीलामानुसविग्रहं पशुपति भोगीन्द्र भूषोज्ज्वलं वीरब्रह्मं सदा शिवं हृदभजे वेद्यान्तवेद्यं परं श्रीगुरुब्रह्मार्पणमस्तु। श्री। శివాయ. బ్రహ్మణే నమః. ఓం గురు బ్రహ్మార్పణమస్తు. గురుభ్యో నమః. హరి ఓం. శాంతి శాంతి శాంతి. గురు బ్రహ్మార్పణం.